रीत्यात्सुतः श्रीमान्नो भगवान् पुराणपुरुषः कुर्यात् सदा मङ्गलम् साङ्ग्रहण्येष्ट्या यजते इमाम् जनतागम् सङ्गृह्णानेति द्वादशारत्नैरशना भवति द्वादशमासाः संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ध्वे मुञ्जाः ऊर्ध्वमेवावरुन्धे चित्ता नक्षत्रम् भवति चित्रम् वा एतत्कर्म यदश्वमेधः समृद्ध्यै ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वव्याधिवारणाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। श्री धन्वन्तरि परिपूर्णानुग्रह कृपा कटाक्ष बल सिद्धिरस्तु आरोग्य दृढकायता सिद्धिरस्तु। ಚೆನ್ನಾಗಿರಲಿ, ಆರೋಗ್ಯ ಕೊಟ್ಟು